प्रजापति इति कथा पूर्वमुक्ता स्वदुहितरं वाच्यं तद्रूपेण दर्शित गत विवेक तद रूप परित्यागे अपि न त्यक्तवान् इति रोहिणी उभूताम् इति तदर्थम् आत्मनमपि नासीत्वान् इत्यः रुक्षरूपेति रोहि द्रक्षो सजातीय स्त्री पुरुषवाचको गतत्रपीति मरीचादिषु पश्यन्नपि नग्न स्फुटावयवच्यम् अतः स्वरूपतः कच्ची संगे जाते अपि दोषरहितो भविष्यति न संज्ञमित्याह तत्सृष्टि इति एकादशे वक्ष्यते न केवलं सा नाशयति किन्तु तस्माविष्ट आदिदेवी की भगन्माया सा योषिन्मयी सर्वधनादिरूपापि योषिन् प्रधाना यद्यपि मार्कण्डेयोऽपि तदा उक्त तथापि कल्पान्तरे सोऽपि अन्यत्र भविष्यति नारायणेव उक्त स्त्रीणां मायात्वमुपपादयति बलमः या करोति इति दिग्विजयनोऽपि स्त्रीजिता इति च सामान्यतः स संगम दूषयित्वा योगे सूत्रं भातकमित्या संगम न कुर्यात् इति प्रमदादिस्ते अस्ति योगेन सुरूपातरणो निषिधा जात्वेऽपि कदाचिदपि योगस्य परं परमां रुरुक्षुः संगत्यागो सामर्थ्यमः मत्सेवेति पतिलब्ध आत्मभावो भगवद्भावो येन अन्यथा सा महदेव योगो हि स्व आत्मयोजक एतमेव आत्मनं संस्कार विषये भगवद्भाव पर्यन्तं नयति तस्सरेतेव स्थानं तत्सति प्रविष्टं नरकं प्रापयति अस्य योगस्य यां योषितं निरयद्वारं प्राहो अनेन स्व उद्योगो निवारित इति बुद्धम् शास्त्रानुरोधेन स्वतः आगतानां बाधभाम् आशङ्क्यमाः यो अपयाति इति शनैर्हृदयं प्रविशन्ति सा योषिन्मयी एतद् व्यामनार्थं देवेन निर्मिता तस्य व्यामोहकत्वेन सिद्धे स्वस्य सुरत्वमिति सिद्धम् अतः संसारो अन्धं तम अतः ताम् आत्मनो मृत्युमीक्षेत अपातत् तथा ज्ञानभावे तो तृणेव कोपमेव आवृतमिति हस्ति बन्धनान्तं तथा क्रियते न एतद् अन्यस्ति परं मन्त्रमित्या या मन्यते या मन्माया पतिर्भायात्वेन मन्यते भार्या पुनः ऋषि भायाति पतित्वेन भासमानम् एवं उभयोरन्योन्यं माया पतिरिति पाठे स्त्रियाः उपदेश ननु स्त्रिया मुक्ति नास्ति इति किमुपदेशनीति तत्र अस्तित्वं श्रीसङ्गतं प्राप्ति न हि स निसर्गस्ति रूप किन्तु स्त्रीसंगीत स्त्रीत्वं प्राप्तं स पतिर्माया वितापत्य ग्रहपदमिति प्रत्युर्विशेषणं संसारजन्यायम् पूर्वं संस्कारवशात् आत्मज्ञाने वृत्ते पतिव्रतं स्वधर्ममिति तत्परित्यागे दोषो भविष्यति न वेति शंका न करते वा किन्तु तम पति आत्मनो मृत्युमेव जानीयादित्याह तम आत्मनमिति पतिरपत्यं ग्रहं च एतत् आत्मको मृत्युं तपसिदं विजानीयात् पूर्वमेव प्रारब्धवशादेव जातम् अधुनापि एवं भावे सर्वथा नास्ति पुनः पुनः प्रवृत्तात्वात् देवापसादितं मृत्युं जानीयात् ननु अनुभवेन तद अनुसारेण वाक्ये आनन्दजनकत्वम् अनुभूयते तथा सति कथं मृत्युरिति आशङ्क्याः मृगयोर्गायनं यथेति यद्यपि मृगयो व्याध मृगान् युनक्ति इति धृत्वा मृगान् किरति आरण्यापेक्षा ग्रामान् उक्तमान् भक्ष्यान् प्रयच्छति गीतं च श्रवणसुखं करोति तथापि बन्धकम् पार्थन्ते तो महद्दुःखम् हेतु अतः ऐहिकं सुखं पालौकिकं सुखं तत्प्रसङ्गजनितं बन्धहेतु तदुपेक्षमेवेत्यर्थम् एवं संगदोषं सर्वं निरूप्य देहदोषं निरूपयति देहेनीति चतुर्भि नित्यास्मात् संस्कृति पुनः तथापि वसगोयां दोषार्थमेव तच्चापि न द्वायां साधनं कथित आदौ देहकृत एव संसारित्या जीवस्थानं प्राप्तेन्द्रेण लोकलोकान्तम् अव्रजन् कर्मफलं भुञ्जानम् एव अविरतं कर्माणि करोति दोषतयं देहस्य निरूपितं निरन्तरं परिश्रमेण न एकत्वस्थिति कर्मफलभोगः कर्मकरणं च इति अन्ते कर्मनिरूपणात् पुनः आवृत्तिरुक्त्वा दोषार्थं च अयं वसेजादित्यः जीवस्येति भूतेन्द्रिय मनोमय आदि भौतिकादिरूप चैतन्य व्यतिरेके न समर्थो भवति इति चिद्रूपस्य जीवस्य अनुगो भवति युक्तस्य समर्थ अचेतन चेतन अपेक्षयति तथापि दोषमः तन्निरोधयति जन्म मरण दोष तथा मरणस्य स्वरूपम् यः तन्निरोधो अस्य मरणमिति अस्य जीवस्य तन्निरोधो देह निरोधो मरणं नेत्रामरोधः सजाते प्रमाणोत्पादनम् सूक्ष्ममेतत् एव धर्मान्तरसकृति पश्चात् सन्तत्य अन्तरोत्पादनम्
इंद्रिय मनसापि विशिष्टानां भिन्नत्वात् अन्यत्वमेव तस्मिन् निरोधे देहाभिमान रोग प्राण त्यागेति धाष्टेन प्रयत्नेन धृत प्राण स प्रयत्न शरीरादि साध्यो भवति तेषु निरुद्धेषु प्रयत्नो अपि गच्छति इति योग तथा निरुद्ध काल कर्म स्वभावानां तथा देवाधिष्ठितानां नियामकत्वाच् अप्रमृत्यु प्रभूतीनां व्यवस्था उत्पत्ति स्वरूपम आविर्भाव स्वरूपे सर्व पदार्थ सन्ति इति परमोक्तम् अतः यावत् दूरे पदार्थानाम् आविर्भवति तावत् आविर्भवन्ति अतः पुनः कारणे समितो देहम् आविर्भवति तथा आविर्भवति इति उक्तम् ननु देह उत्पत्ति प्रलयाभ्यां जीवस्य तथात्वं कथम् इति चेत् तत्राह द्रव्योपलब्धि स्थानस्येति द्रव्याणां रूपादीनाम् उपलब्धि ज्ञानस्य तथा स्थानं गोलकरूपम् तस्य यदा द्रव्यापेक्षया योग्यता द्रव्येण याम् अयोग्यता काचकामलादिभिर्भवति तदेव चक्षुषोऽपि अयोग्यो भवति तदेव द्रष्टुरपि गोलके आच्छने प्रमाणं प्रमात्वमपि अयोग्यता तदा द्रष्टुत्वं योग्यता अनयोरिति दर्शनकरणं कर्तृत्वं च अनयोर करणकर्त्वं योग्यत्वेन च एक श्लोक पाठे अर्थ श्लोकद्वय पाठे तो द्रव्योपलब्धि स्थानस्य सर्वद्रव्य व्यवहार रसाधारकस्य देहस्य तथा द्रव्य अपेक्षा सर्वद्रव्य व्यवहारे अयोगता तत्पंचत्व मरणमित्यर्थ ऐसा यह स्वभाव सचेत सर्वात्मना निवृत्ति तथा कारण लीनितिज्ञ तथा पंचभूतेभ्यो आविर्भूतो देह स्वकार्यं चेत् न करोति तदा कारणात्वात् पंचत्वमेव जीवस्य तु तथात्वम् अहं मानातम् द्रव्यदर्शनं द्रव्याणाम् उपलब्ध श्वासादिकार्यकरण सामर्थ्यात् सेव देहस्य उत्पत्ति मध्ये प्रवेश अभिमान जीवस्य ततदष्टान्त महा यथा अक्षण इति अक्षणो गोलको द्रव्यावसवयवस्य रूपादेः देव दर्शन योग्यता काच कामलादिभिः तदेव चक्षुष इत्यादि पूर्वत् एवं सर्वेषां बाधकत्वे किं कर्तव्यमिति चिन्तां परि शास्त्रार्थोपसंहरति तस्मा इति द्वयेन त्याज कर्तव्यभेदेन तदवथमं त्याजमः तस्मा इति त्रयं त्यक्तव्यं भयं दैन्यं संभ्रमं च उत्तालता संभ्रम देहादीनां परमेव सिद्धत्वात् कार्यबाधनमपि परमेव अनुवर्तन्ते अंगीकृता ग्लानिर्न दोषाय उत्तालता जीवस्य गतिरुक्तेव अतः जीव गतिं बुद्ध्वा देह गति दोषातिक्रमं सौढा धीरो भूत्वा बाधकं संगम त्यक्त्वा चरेत् न एकत्र तिष्ठेत् इति अर्थः एवं बहिः स्थितिम् उक्त्वा अन्तःस्थितिमः सम्यग् इति सम्यक् आत्मदर्शनं यास्यां तस्य बुद्धि योगो वैराग्यं च अंगम तथा स्वात्मनं निरयतः इति श्रीमद्भागवत इति श्रीमद्वल्लभ आत्मजं वल्लभचितायां तृतीय स्कंदे 31 अध्याय विवरणं संपूर्णं 300 अध्यायः कालस्य बाधकत्वे हि निषिद्धात् फलमीरितं निषिद्ध रूपता च उक्त्वा पुण्यस्य फलमीर्यते त्रिविधस्यापि धर्मस्य द्वात्रिंशस्य फलमुच्यते ज्ञानं मुख्यं फलं तस्य ससाधनमुच्यते अधोगति मध्यगति पूर्वमत्त निरूपिता उत्तमा मोक्षपर्यन्तं यथा स्यात् तद्योच्यते अतः प्रथमं तामस धर्मं सफलमः चतुर्भिः अथेति पुरुषार्थतयं तस्यार्थं साधनं परं फलं च तादृशं तस्य नाशः च वनते प्रथमं स्वरूपमः अथेति उद्वेग गतित्वात् भिन्न प्रकम यो गृहमेधियान एव धर्मानाचरति आश्रम धर्मापि गृहस्था गुणा इति च गृहमेधिनोऽपि उक्तं धर्मान एव निषिद्ध व्यावृत्ति अवसानम् उभयत्र सम्बन्धः धर्मात्मा गृहे तिष्ठति नेत्रां काम्य परत्वमेव इत्यः धर्मार्थं च कामं च धर्मे बहुवचनं पश्चात् निरूपणं च तस्य मोक्षोपयोगी अपि ज्ञापयितुं यथा यन्नं भुक्त्वा कुष्याद् अन्नम् उत्पादयति धनेन धनं वर्धयति धर्मेण अपमृत्युं दूरीकृत्य पुनः धर्मं वर्धयति इति तथा तं प्रतिपूरयति एवं धर्मार्थं कामपरो अपि तद्विषयत्वेन भगवत्परत्वेन तदापि न काचित् चिन्ता भगवतेव मोक्षपरिवेशनात् अतः तादृशोऽपि भगवद्वैमुख्येन एव सर्वं करोति इत्यः सचाभिति भगवान् कामं दूरीकरोति इति कामरक्षार्थं भगवत्परित्यागः कामेन विवेकाभावो वा
भगवत धर्मेषु भगवान एव सेवन न तो अन्यम तद्वैमुख्यात् ज्ञान विधि ऋतुर्विदेवान पितृंच यजति सर्वत्र अग्निहोत्रादि कर्मेषु देवीषु पितृस्य च तृप्तिर्भवति तदर्थम यह कर्माणि करोति स राजसेति। वस्तुतो देवादि श्रद्धे आक्रांतमति पितृदेव संतर्पणमेव व्रतम यस्य तादुस्तैक्षादितं फलं प्राप्नोति इत्या गत्वेति। चांद्रमसं लोकं गत्वा पश्चात् अग्निविद्यया पुनरिहेव इष्यति सोमपायति न सोम व्यतिरेक्ते यागिरिदं फलं सिद्ध्यति इति उक्तम्। तस्य फलस्य परिमित कालस्य अकालत्वमः यदेवेति यदेव भगवान् चेति तदेतेषां लोकः क्षयमान्ति तत्सैनं वर्षा अपि भवति इति तद्भावार्थमः अहीन्द्रशय्यायामिति च शेषायि तदेव शेते संवत्सरान्तरेऽपि तादृशफलो भवति इति तद्भावार्थमः अनन्त आसन इति हरिरिति भगवत् शयनं सर्वसुखार्थं तदा गृहमेदीनां लोका क्षयमान्ति तेषामेव लोकानां क्षयो न तु त्रैलोक्य। अतः सात्विकानां निष्कामानां धर्मं सफलमाह ये स्वधर्ममिति फलार्थं धर्मं कृत्वा देहादि प्रसादिति पुनः न धर्मं कुर्वन्ति सो अद्रोहम् अपेक्षिता करणे हेतु धीरा इति धर्मार्थं तु धर्मं दुह्यन्तेव अतः तद्भावत्यर्थमं कामार्थयतमिति काम अर्थस्य हेतु धर्मद्वये तादृशं धर्मद्रोहं न कुर्वन्ति तेषां निवृत्ति धर्माधिकारमः निस्संगा इति बहिर्संग परित्याग तत्संगेन च यानि कर्माणि क्रियन्ते तेषामपि परित्याग अन्यथा सापेक्षत्वात् अन्यतर परित्यागो न संभवति प्रशान्तस्येति इंद्रिय विक्षेप भाव रजोगुण भाव उक्त विवेकवर्ती शुद्धा मेधा येषाम् एवं साधन चतुष्टमक्तं वैराग्यं संन्यासं योगं च सांख्यं च इति तदनन्तरं धर्माभावे पातित्वं स्यादिति तद्धर्म निरूपण पूर्वकं दोषतः भावमाह निवृत्तिरिति निवृत्ति धर्म वैराग्योपादय भगवत धर्म चतुर्थ आश्रम धर्म तथा निराता इति धर्मरेव नित्य सिद्धि अहम ममेति दोषद्वया भावमाह निर्ममं निरहंकार इति अंतःकरण शुद्धिश्च महान दोष इति साधन पूर्वकं तदभावमाह स्वधर्माख्य इति स्वधर्मादास रूप निवृत्ति दर्शन एवं ज्ञान कर्मणो फलम सूर्य द्वारेणेति पुरुष प्रकृति परम ब्रह्मांडात्मकं व्यावर्तमेव पुरुषोत्तम विशिनष्टि परे कालादे अवरे ब्रह्मादे तेषां नियंता सर्वस्यापि समवायि अस्य उत्पत्त्यादि निमित्तं च साकारं च नियंतारं समवायि निमित्तकं तेषां काल नियमनमः द्विपरार्धवसानेति तो शब्द कल्पांतर व्यावर्त्यार्थं ये तावत् परस्पर ब्रह्मणो लोक मध्य आसते अतस्ते परचिंतिका पुरुषोत्तमत्वेन चिन्तयति परस्य भगवतवान् भगवत भक्तानामेव तादृश धर्मयुक्तानां पुरुषोत्तम प्राप्ति नान्येषामिति वक्तुम् अनेषां प्रकरणेव चिन्तिका इति पूर्वं फलमपि हिरण्यगर्भोपासकानामित्याहुः तद्भिन्नक्रमे निमित्तभावात् चिन्तनम् त्रैविधस्य वक्तव्यत्वाः क्षामाभि अनलानि नियमयन्ति भूतानि मनश्चेन्द्रियाणि अर्थाविषया भूतादि अहंकार ते परितकृतं वृत्तं वा ब्रह्माण्डं सर्वमेव प्रति संजर्यो प्रतिकूलेन संहर्तुं इच्छुः यदा भगवान् एव भवति तदा स्वयंभू ब्रह्मा प्रकृतिं विशति हरिः गुणतया आत्मा न तु भगवद्भक्त तस्य ब्रह्मते परं पराख्यां कालम् अनुभूयेति परशब्देन ब्रह्मणः शतवर्षमायु न तो मुक्त्यर्थं ब्रह्मा जायते पुनरिति पूर्वमपि स एवं विधैव तत्सहचारापि प्रकृतयो लीना भवन्ति एवं परत्वेति ये परत्वमुत्वा लोकान्तरे वा गत्वा भगवन्तम् अनुप्रविष्टा नारदादयो अध्ययन येन वा योगिनो योगाधिकारयुक्ता विरागा इति योगफलफलानि तानि तेषां जातानि ते तु ब्रह्मतुल्यम् अतः तेनेव साकं भ्रमणा स अमृत अक्षरात्मकं पुरुषं पुराणं पुरुषत्यादिकत्वं ब्रह्म शब्दवाच्यम् मूलभूतं प्रधानं प्रकृति पुरुषोत्पादकम् उत्पादयन्ति न तु पुरुषोत्तमे गच्छति ततः हेतु अगात अभिमान न गत अभिमानो यत् वस्तुतः कर्ता भगवान् नारदादया स्वात्मन